एकविंशः सर्गः रावणतृणीकरणम्। तस्य तद्वचनम् श्रुत्वा सीता रौद्रस्य रक्षसः आर्तादीनस्वरादीनम् प्रत्युवाच शनैर्वचः। दुःखार्ता रुदती सीता वेपमाना तपस्विनी चिन्तयन्ती वरारोहा पतिमेव पतिव्रता। तृणमन्तरतः कृत्वा प्रत्युवाच शुचिस्मिता निवर्तय मनो मत्तः स्वजने क्रियताम् मनः। न माम् प्रार्थयितुम् युक्तम् सुसिद्धिमिव पापकृत्। अकार्यम् न मया कार्यम् एकपत्न्या विगर्हितम्। कुलम् सम्प्राप्तया पुण्यम् कुले महति जातया। एवमुक्त्वा तु वैदेही रावणम् त्वम् यशस्विनी राक्षसम् पृष्ठतः कृत्वा भूयो वचनमब्रवीत्। नाहमौपैकी भार्या परभार्या सती तव। साधु धर्ममवेक्षस्व साधु साधुव्रतम् चर। यथा तव तथान्येषाम् दारारक्ष्या निशाचरा। आत्मानमुपमाम् कृत्वा स्वेषु दारेषु रम्यताम्। अतुष्टम् स्वेषु दारेषु चपलम् चलितेन्द्रियम्। नयन्ति निकृतिप्रज्ञम् परदाराः पराभवम्। इह सन्तो न वासन्ति सतो वा नानुवर्तसे। तथा हि विपरीता ते बुद्धिराचारवर्जिता। वचो मिथ्या प्रणीतात्मा पथ्यमुक्तम् विचक्षणैः। राक्षसानामभावाय त्वम् वा न प्रतिपद्यसे। अकृतात्मानमासाद्य राजानमनये रतम्। समृद्धानि विनश्यन्ति राष्ट्राणि नगराणि च। तथेयम् त्वाम् समासाद्य लङ्का रत्नौघसङ्कुला। अपराधात्तवैकस्य न चिराद्विनशिष्यति। स्वकृतैर्हन्यमानस्य रावणादीर्घदर्शिनः। अभिनन्दन्ति भूतानि विनाशे पापकर्मणः। एवम् त्वाम् पापकर्माणम् वक्ष्यन्ति निकृता जनाः। दिष्ट्यैतद्व्यसनम् प्राप्तो रौद्र इत्येव हर्षिताः। शक्या लोभयितुम् नाहम् ऐश्वर्येण धनेन वा। अनन्या राघवेणाहम् भास्करेण प्रभा यथा। उपधाय भुजम् तस्य लोकनाथस्य सत्कृतम्। कथम् नापोपधास्यामि भुजमन्यस्य कस्यचित्। अहमौपैकी भार्याः तस्यैव वसुधापतेः। प्रतस्नातस्य विप्रस्य विद्येव विदितात्मनः। साधु रावण रामेण माम् समानय दुःखिताम्। वने वासितया सार्धम् करेण्वेव गजाधिपम्। मित्रमौपैकम् कर्तुम् रामस्थानम् परीप्सता। वधम् चानिच्छता घोरम् त्वयासौ पुरुषर्षभः। विदितः स हि धर्मज्ञः शरणागतवत्सलः। तेन मैत्री भवतु ते यदि जीवितुमिच्छसि। प्रसादयस्व त्वम् चैनम् शरणागतवत्सलम्। माम् चास्मै प्रयतो भूत्वा निर्यातयितुम् अर्हसि। एवम् हि ते भवेत् स्वस्ति सम्प्रदाय रघूत्तमे। अन्यथा त्वम् हि कुर्वाणो वधम् प्राप्स्यसि रावण। वर्जयेत् वज्रमुत्सृष्टम् वर्जयेत् अन्तकश्चिरम्। त्वद्विधम् तु न संक्रुद्धो लोकनाथः स राघवः। रामस्य धनुषः शब्दम् श्रोष्यसि त्वम् महास्वनम्। शतक्रतुविसृष्टस्य निर्घोषमशनेरिव। इह शीघ्रम् सुपर्वाणो ज्वलितास्यायिवोरगाः। इषवो निपतिष्यन्ति रामलक्ष्मणलक्षणाः। रक्षांसि परिनिघ्नन्तः पुर्यामस्याम् समन्ततः। असम्पातम् करिष्यन्ति पतन्तः कङ्कवाससः।
राक्षसेन्द्रमहासर्पान् स रामगरुडो महान् उद्धरिष्यति वेगेन वैनतेय इवोरगान् अपनेष्यति माम् भर्ता त्वत्तः शीघ्रमरिन्दमः असुरेभ्यः श्रियम् दीप्ताम् विष्णुस्त्रिभिरिवक्रमैः जनस्थाने हतस्थाने निहते रक्षसाम् बले अशक्तेन त्वया रक्षः कृतमेतद् असाधु वै आश्रमम् तु तयोः शून्यम् प्रविश्य नरसिंहयोः गोचरम् गतयोर्भ्रात्रोः अपनीता त्वया धमा न हि गन्धमुपाघ्राय रामलक्ष्मणयोस्त्वया शक्यम् सन्दर्शने स्थातुम् शुनाशार्दूलयोरिव तस्य ते विग्रहे ताभ्याम् युगग्रहणमस्थिरम् वृत्रस्येवेन्द्रबाहुभ्याम् बाहोरेकस्य निग्रहः क्षिप्रम् तव सनाथो मे रामः सौमित्रिणा सह तोयमल्पमिवादित्यः प्राणानादास्यते शरैः गिरिम् कुबेरस्य गतोऽथ बालयम् सभाम् गतो वा वरुणस्य राज्ञः असंशयम् दाशरथेर्न मोक्ष्यसे महाद्रुमः कालहतोशनेरिव इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये 24सहस्रिकायाम् संहितायाम् सुन्दरकाण्डे रावणतृणीकरणम् नाम 21 सर्गः।